गभस्तिनेमि स्वस्थस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृग्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाचारः स्वापतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाह्यस्वभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिददाक्षः स्याज्जाक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यगभीरो गहनो गुप्तचक्रगदाधरः वेदास्व्यङ्गोचितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिविसृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजम्बिषक् संन्यासकृच्चमस्यान्तो निष्ठा शान्तिः परायणः शुभाङ्गस्यान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्चिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधश्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दी ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति चिन्ह संशयः उदीर्णः सर्वतक्षुः अनीशः शाश्वतशिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अच्छिष्मानच्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरसुरः जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुः विष्णु वीरोऽनन्तो धनञ्जयः ब्राह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मविवर्धनः ब्राह्मविद् ब्राह्मणो ब्राह्मी ब्रह्माग्नो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतस्तोत्रारणप्रियः पूर्णः पूर्णयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवास्तिरकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुद्धरोदापराजितः विश्वमूर्ति महामूर्तिः दीपमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकोनैकस्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गदी वीरः विषमो शून्यो घृताशीरचलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो
द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनिशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहरदो महागर्तो महाभूतमहानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृता वपुः सर्वतो सर्वतोमुखः सुलभसुवत्रसिद्धः शत्रुजिच्चित्रुतापनः न्यग्रदोदुम्बरो शस्तः शनूरान्द्रनिषूदनः सहस्राची सप्तजिह्वः स्तपैदा सप्तवाहनः अमूर्तिरनगो चिञ्चो भयकृद्भयनाशनः अनुर्बहुत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतश्रुधृतस्वास्थ्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्यवान् सात्विकः सज्जः सत्यधर्मपरायणः अभिप्रायः प्रियार्होहः प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचिर्हुत्वभुग्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हृतभोग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्वन्न सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतनतमः तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमोज्जितशासनः शब्दातिगा शब्दसहः शिशिरशर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनामरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्री जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रचिराङ्गदः जननो जनजन्मादिभिः भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगस्पदाचारः सत्पदाचारः प्राणदः प्रणवः पनः प्रमाणं प्राणनिलयः प्राणदुत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममुच्चजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रप्रितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृत् यज्ञे यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्क्रुघ्नुन्नन्दकी चक्रे शाग्नधन्वा गदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्क्रुभ्रुन्नन्दकी चक्रे शाग्नधन्वा गदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओं नमः इति वनमाली गदी शार्गी शङ्की चक्री च नन्दकी श्री सर्वप्रहरणायुध ओं नमः इति वनमाली गदी शार्गी शङ्की चक्री च नन्दकी
శ్రీమన్నారాయణో విష్ణుః వాసుదేవోభిరక్షితు శ్రీమన్నారాయణో విష్ణుః వాసుదేవోభిరక్షితుః.